स्फुरत् सहस्रारशिखातितीव्रम् सुदर्शनम् भास्कर कोटितुल्यम् सुरद्विषाम् प्राणविनाशि विष्णोः चक्रम् सदाहम् शरणम् प्रपद्ये विष्णोर्मुकोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्त तम् पाञ्चजन्यम् शशिकोटिशुभ्रम् शङ्खम् सदाहम् शरणम् प्रपद्ये हिरन्मयीम् मेरुसमानसाराम् कौमोदकीम् दैत्यकुलैकहन्त्रीम् वैकुण्ठवामाग्रकराभिमृष्टाम् गदाम् सदाहम् शरणम् प्रपद्ये रक्षोऽसुराणाम् कठिनोऽग्रकण्ठच्चेदक्षर शोणितदिग्धदारम् तम् नन्दकम् नाम हरेः प्रदीप्तम् खड्गं सदाहं शरणं प्रपद्ये यज्जानिनादश्रवनात्सुराणां चेतांसि निर्मुक्ता भयानि सद्यः भवन्ति दैत्याशनिबानवर्जि शांगम सदाहं शरणं प्रपद्ये इमम् हरेः पञ्चमहायुधानाम् स्तवम् पठेत्योऽनुदिनम् प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति वने रणे शत्रुजलाग्निमध्ये यदृत्सयापत्सु महाभयेषु इदं पठन् स्तोत्र सुखी भवेत् भवेत्तत्कृत सर्वरक्षः सशङ्खचक्रं स गदासिशाङ्गम् पीताम्बरम् कौत्सुभवत्स चिह्नम् श्रिया समेतोज्ज्वलशोभिताङ्गम् विष्णु सदा हम प्रपद्ये जले रक्षतु वाराह स्थले रक्षतु वामन अटव्यां नारसिंहश्च सर्वतः पातु केशवः इति श्री परमहंस परिव्राजकाचार्य श्रीमच्छङ्कराचार्यविरचितम् पञ्चायुधस्तोत्रम् सम्पूर्णम्